सूक्त से भगवान का अभिषेक करेंगे। ओम प्रारंभ कीजिएगा। ओम हरि ओम। ओम नमो भगवते रुद्राय। ओम नमस्ते रुद्रमण्डपभुतो दैषभे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः। यादविदः शिवतमा शिवं बभूवने धनुः शिवाशरव्यायातपदयानो रुद्रमणया याते रुद्रनिपातनोरघोरापापकाशिनी दयानस्तनभाषन्तमया गिरिशन्ताभितागशीः रामशङ्किरिणन्दहस्ते बिभर्ष्यस्तवे शिवाङ्किरत्रदाङ्कुरमाहिगुंसे पुरुणं जगत् शिवेन वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वमित्यगत यक्ष्मगुं सुमनासत अध्यवोचदधिमत्ता प्रथमो देव्योऽभिषक् अहेतुश्च सर्वाञ्जम्भयन् सर्वाष्टयादधान्यः असव्यस्ताम्रो अर्णवतमभ्रस्व मङ्गलः ते चेमागुं रुद्राभितो दिक्षुश्रताः सहस्रणो वैशाखुं हेडयेमहे असह्यापसर्पजनेन क्लेभो विलोहितः उदेनं गोपा अदृशन्नदृशन्नदहार्यः उदेनं विश्वाभूतानि च दृष्टो मृणयादिनः नमोऽस्तनेन क्लेवाय सहस्राक्षाय मीढिते अथो ये अस्य सत्त्वादो हन्तेभ्यः करन्नमः प्रपञ्चधन्वनस्त्वमभयोरार्तियोज्या याष्टदेहस्त इषवः पराता भगवो भव अवदत्यधनस्त्वं सहस्राक्षसते दधे निषेध्यशिल्यानां मुखाशवो नः सुमना भव विस्कन्दनकवर्जना विशल्यो बाणवाङ्मुता अनेकन्दस्येनव आभुरस्य ऋषन्नथिः याते हेतर्मेढुष्टमहस्ते बभूव ते धनुः तयास्मान् विश्वतत्त्वमयक्ष्मया परिभुज नमस्ते अस्माजधाजानातताय धृष्णवे उभाभ्यामुदते नमो बाहुभ्यां नमो धन्वने परिते धन्वनो हेतरस्मान् प्रणक्त विश्वतः अथो यगिषतिस्तवारे अस्मन्निधे हितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशाञ्जपतये नमो नमो वृक्षेभ्यो हरिकेतेभ्यः पशूनाम् पतये नमो नमः सस्मिञ्जनाजन्विषेमते बुद्धीनां पतये नमो नमो बभ्रशाय विद्याधिनेन्नाथां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्ये जगतां पतये नमो नमो रुद्राय ददामिने क्षेत्राणां पतये नमो नमः सूताय हत्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भवन्ते वारिवस्कृतायौषधीनां पतये नमो नमः उच्चैर्घोणाय क्रन्दयते बुद्धीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः नमः सहमानाजनव्याधिनीनां पतये नमो नमः ककुभाजनशङ्किने स्तेनानां पतये नमो नमो निशङ्किन इसुधिमते तस्कराणां पतये नमो नमो वञ्चते परवञ्चते स्तायूनां पतये नमो नमो निचेतवे परचरायारण्यानां पतये नमो नमः स्रुकाभिभ्यो यघागुंसद्भ्यो पुष्टतां पतये नमो नमः सुमद्भ्यो नक्तञ्जनभ्यः प्रकुन्दानां पतये नमो नमः पुष्णेशने गिरिजराजकुलुञ्जानां पतये नमो नमः इषुमद्भ्यो धन्वाभिभ्यस्तवो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यस्तवो नमो नमः आयच्छद्भ्यस्तवो नमो नमोऽस्यद्भ्यो विधियद्भ्यस्तवो नमो नमः आसीनेभ्यश्रियानेभ्यस्तवो नमो नमः स्वमद्भ्यो जाग्रद्भ्यस्तवो नमो नमस्तिष्ठद्भ्यो धावद्भ्यस्तवो नमो नमः सभाभ्यः सभावद्भ्यस्तवो नमो नमः अश्वेभ्यो अश्वपदिभ्यस्तवो नमः नमः आद्याधिनेभ्यः विविध्यन्तेभ्यस्तवो नमो नमः उगणाभ्यद्रुगुंहतेभ्यस्तवो नमो नमः कृत्स्येभ्यः कृत्सपदेभ्यस्तवो नमो नमः प्रातेभ्यो प्रातपदेभ्यस्तवो नमो नमः गणेभ्यो गणपतिभ्यस्तवो नमो नमः विरूपेभ्यो विश्वरूपेभ्यस्तवो नमो नमः महद्भ्यः क्षुल्लकेभ्यस्तवो नमो नमः रथेभ्यो रथेभ्यस्तवो नमो नमः रथेभ्यो रथपदेभ्यस्तवो नमो नमः सेनाभ्यः सेनानिभ्यस्तवो नमो नमः क्षत्रुभ्यः सङ्ग्रहेतृभ्यस्तवो नमो नमः नक्षत्भ्यः ऋतुकार्येभ्यस्तवो नमो नमः कुलालेभ्यः
कर्माणेभ्यस्तभो नमः पुज्यस्तेभ्यो निषादेभ्यस्तभो नमः इन्द्रभ्यो धर्मकृद्भ्यस्तभो नमः मृगयभ्यस्मरेभ्यस्तभो नमः स्वभ्यस्वपदेभ्यस्तभो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च दिगण्ठाय च नमः कवर्तिने च व्यक्तकेताय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च विविष्टाय च नमो नीढुष्टुमाय च शेषुपते च नमो प्रस्ताय च वामनाय च नमः बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आश्वेताय च राज च नमः शीघ्रियाय च शेभ्याय च नमः ऊर्ण्याय च संज्ञाय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपगृहाय च नमो जगन्याय च बुद्ध्याय च नमः सोभ्याय च प्रजहर्याय च नमो याम्याय च क्षेम्याय च नमः उर्मर्याय च कल्याय च नमः श्लोक्याय च साम्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रदश्रवाय च नमः आसुषेनाय च अनुरधाय च नमः शूराय च अभिन्नते च नमः वर्मणे च रोचने च नमः बिल्पणे च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दन्दुभ्याय च अनन्याय च नमो विष्णवे च प्रभृताय च नमो दूताय च प्रेताय च नमो निशङ्किने चेषु धिपते च नमः तीक्ष्णे च वेदाय धने च नमः स्वाजधाय च सधर्मणे च नमः श्रुत्याय च वत्स्याय च नमः काट्याय च नीत्याय च नमः सूत्याय च सरस्याय च नमो नाट्याय च वैशन्याय च नमः कोप्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो वेद्याय च विद्युत्याय च नमः ईन्द्रियाय च दव्याय च नमो वाक्याय च गणेष्ट्रियाय च नमो वास्तव्याय च वास्तुपाय च ॐ नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शृङ्गाय च वटुपतये च नमः उग्राय च भीमाय च नमो अग्ने वधाय च दूरे वधाय च नमो अन्त्रे च अनीयसे च नमो वृक्षेभ्यो हरिकेतेभ्यो नमस्ताराय च नमः शुम्भवे च वजोभवे च नमः शङ्कराय च वयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च पूर्याय च नमः पार्याय च वार्याय च नमः प्रकरणाय चोत्तरणाय च नमः आदात्याय च दात्याय च नमः शिष्टाय च भेद्याय च नमः सिकट्याय च प्रभात्याय च नमः हिरण्याय च प्रपथ्याय च नमः किलोषकाय च क्षयनाय च नमः कमर्दिने च पुलस्त्याय च नमो गोष्ठ्याय च कृत्याय च नमस्तल्प्याय च दिनेत्याय च नमः काट्याय च गह्वरेर्थाय च नमो हृदयाय च नमेष्ट्याय च नमः पाकुंधव्याय च रजस्याय च नमः शुष्काय च हरित्याय च नमो लोप्याय च लोप्याय च नमः ऊप्याय च सूर्याय च नमः पन्याय च वर्णघट्याय च नमः मुहुर्माणाय च अभिन्नते च नमः आख्यदते च प्रख्यदते च नमो विक्रिकेभ्यो देवानां हृदयेभ्यो नमो विक्षेणकेभ्यो नमो विजन्मत्येभ्यो नमः आनरहतेभ्यो नमः आमेवत्येभ्यः प्रापे अन्धजस्पदे दरिद्रण्येरलोहिता येषां पुरुषाणामेनां पशूनां माभेर्मा रोमो वेदान्यञ्जनां पदौ याते रत्ननिवातमो शिवा विश्वाहवेदिके शिवा रुद्रस्य भेदिके दयानो मृणधीमसे इमागो रुद्राय तमसे कभद्रे क्षयद्वीराय प्रभरामहे मतिम् यथा न श्रवणद्विपदे चतुष्पदे विश्वं दुष्टङ्ग्रामे अस्मिन्ननादरम् प्रणयनो रुद्रो तनोमयस्पदे क्षयद्वीराय नमसा विधेमते यच्छज्ञयोष्टमणिराजदेवता ततश्यावतवरुद्रप्रणीतो मानो महान्तपदमानो भगन्मानोक्षन्तपदमानवुक्षिकम् मानो विधेः पितरं बोधमातरं प्रियामानस्तनुवो रुद्रवीरिणः मानस्तोकेन नये मान आयुषमानो गोषमानो अश्वेरवीरिणः वीरान्मानो रुद्रभावितो विधेर्हविद्वन्तो नमसा विधेमते आराध्य गोघ्रवतपूर्णिग्ने क्षयद्वीराय स्मृमस्मेतेऽस्तु रक्षा च नो अथ च देव प्रोक्यथा च दर्शन्म यच्छद्विवरः स्तुहिष्वदङ्गन्तसदयमानं मृगन्नभेवपमहत्तमग्रम् प्रणाज मित्रे रुद्रस्तवानो अन्यन्ते अस्मन्नपबन्धसेनाः परिणो रुद्रस्य हेतनवृणक्वरिपेटस्य धर्मजनधायोः अवस्थिरामघवद्भ्यस्तरिष्वमेढस्तोकायतनयाय प्रणय मेढस्तमशवतमनिभोनः भव परमे वृक्षाय धन्निधाय तद्जन्मसान आदरविनाकं विभ्रदागे विकृतविलाहितमस्ते अस्तु भगवः यास्ते सहस्रगुण हेतयोन्यमस्मिन्नेव वन्दताः सहस्राणि सहस्रधा बाहुवोस्तव एतयः तासामीशानो भगवः पराचेनामुखाकृति भगवते साम्ब सदाशिवाय नमः संक्षिप्तविषेकं समर्पयामि नमः पार्वतीपतये हर हर